साक्षर संलक्ष्य मक्षरं व्याप्यथ स्थितम् अग्निज्वालसमं नादं बिन्दोरेखसमन्वितम् अग्निज्वालसमाक्रान्तं मनोमलपिशोधनं दैदीप्यमाने रत्पद्मे तत्पदं नौमि निर्मलम्। ॐ नमो अर्दिवीशेभ्यः ॐ सिद्धेभ्यो नमो नमः। ॐ नमः सर्वसूरेभ्यः उपाध्येभ्यो नमः। ॐ सर्वसाधुभ्यः तत्त्वदृष्टिभ्यो नमः। ॐ नमः सुतबोधेभ्यः चारित्रेभ्यो नमो नमः। श्रेयसस्तु श्रेयस्त अर्हदष्टकाम शुभं स्थानेष्वसो सन्न्यस्तं पृथग्बीज समन्वितम् आद्यं पदं शिरो रक्षेत् परं रक्षतु मस्तकं तृतीयं रक्षे नेत्रे द्वये तुर्यं रक्षे च नासिकाम्। पंचमं तु मुखं रक्षेत् षष्ठं रक्षतु घाटिकां सप्तमं रक्षनाभ्यन्तं पादान्तं चाष्टमं पुनः पूर्वं प्रणवतः शान्ताः सरेफो द्वित्रिपञ्चशान् सप्ताष्टादश सूर्याङ्कान् श्रितो बिन्दुस्वरान् पृथक्। नामाक्षराधस्तु पञ्चदर्शनबोधकं चारित्रेभ्यो नमो मध्ये ह्रीं शान्तसमलङ्कृतं जम्बूवृक्षधरो द्वीपः क्षीरोदधि समावृतः अर्हदष्टकरष्टे काष्ठाधेष्टेरलङ्कृताः। तन्मध्ये संगतो मेरुः कूटलक्षैरलङ्कृताः उच्चैरुच्चैरसस्तारा तारामण्डलमण्डिताः तस्योपरि सकारान्तं बीजमध्यस्य सर्वगं नमामि बिम्बं मार्हान्तं ललाटस्थं निरञ्जनम्। अक्षयं निर्मलं शान्तं बहुलं दात्योज्योजितं निरीहं निरहङ्कारं सारं सारतरं घनम् अनुद्भूतं शुभं स्फीतं सात्विकं राजसम्मतं तामसं वीरसम्बुद्धं तेजसं सर्वरीशम्। साकारं च निराकारं सरसं वीरसं परं परापरं परातीतं परं परं परापरं सकलं निष्कलं तुष्टं निर्वृतं भ्रान्तिवर्जितं निरञ्जनं निराकाङ्क्षं
निर्लेपं वित्तसंशयम्। ब्राह्मणमीश्वर शुद्धम बुद्धम सेदं भङ्गुरं ज्योतिरूपं महादेवं लोकालोकप्रकाशकम् अर्हताख्या सर्वान्तः सरेफो बिन्दुमण्डितः तूर्येश्वर समायुक्तो बहु ध्यानादिमालितः। एक वर्णं द्विवर्णं च त्रिवर्णं तुर्यवर्णिकं पञ्चवर्णं महावर्णं सपरं चापरापरम् अस्मिन् बीजे स्था सर्वे ऋष्वाथा जिनोत्तमान् वर्णैर्निजैर्निजैर्युक्ता ध्याताभ्यास्तत्र सङ्गताः। नादश्चन्द्र समाकारो बिन्दुर्नीलसमप्रभा कलारोढ समाक्रान्ताः स्वर्णाभा सर्वतोमुखा शिराः सल्लिनीकारो विलीनो वर्णताः स्मृता वर्णानुसारी संलीनं तीर्थकरणमण्डलं नमः। प्रभो पुष्पदन्तौ नादस्थी समाश्रितो बन्धु मध्य गतौ नेमि सुब्रतो निनृतमौ पद्म प्रभु वशपूज्यौ कला पद्मधेश्रितौ शिरस्थित संलीनौ सुपार्श्वासुजनोत्तमनौ। शेषास्तीर्थकरा सर्वे रहस्थानि नियोजिता माया बीजाक्षरं प्राप्तः चतुर्विंशत्यर्हतां गतरागद्वेषमोहा सर्वपापविवर्जिता सर्वदा सर्वलोकेषु ते भवन्तु जिनोत्तमाः। देवस्य चक्रं तस्य चक्रस्य या विभा तया छादित सर्वाङ्गं मां हिंसतु पन्गाः। देवस्य चक्रं तस्य चक्रस्य या विभा तया छादित सर्वाङ्गं मां हिंसतु नागनी। देवस्य चक्रं तस्य चक्रस्य या विभा तया छादित सर्वाङ्गं मां हिंसतु गौनिशाः। देवस्य चक्रं तस्य चक्रस्य या विभा तया छादित सर्वाङ्गं मां हिंसतु वृश्चिकाः। देवस्य चक्रं तस्य चक्रस्य या विभा तया छादित सर्वाङ्गं मां हिंसतु काकुनि। देवस्य चक्रं तस्य चक्रस्य या विभा तया छादित सर्वाङ्गं मां हिंसतु डाकुनि।
देवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वांगां मां हिंसतु शाकनी देवदेवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वांगां मां हिंसतु राकनी देवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वांगां मां हिंसतु लाकनी देवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वांगां मां हिंसतु शाकनी देवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वांगां मां हिंसतु हाकनी देवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वांगां मां हिंसतु भैरवा देवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वांगां मां हिंसतु राक्षसा देवस्य चक्र तस्य चक्रस्या विभा तया छादित सर्वांगां मां हिंसतु व्यन्तराः देवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वांगां मां हिंसतु भेकसाः देवस्य चक्र तस्य चक्रस्या विभा तया छादित सर्वांगां मां हिंसतु लीनसाः देवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वांगां मां हिंसतो ग्रहा देवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वांगां मां हिंसतु तस्कराः देवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वांगां मां हिंसतु वन्यः देवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वांगां मां हिंसतु शृङ्गिणः देवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वांगां मां हिंसतु दंष्टिरा देवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वांगां मां हिंसतु रेल्पाः
देवदेवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वाङ्गं मां हिंसतु पक्षिणः देवदेवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वाङ्गं मां हिंसतु मोद्गलाः देवदेवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वाङ्गं मां हिंसतु जृम्भिका देवदेवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वाङ्गं मां हिंसतु तोयिता देवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वाङ्गं मां हिंसतु सिंहका देवदेवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वाङ्गं मां हिंसतु शोकराः देवदेवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वाङ्गं मां हिंसतु चेत्रिका देवदेवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वाङ्गं मां हिंसतु हस्तिनः देवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वाङ्गं मां हिंसतु भूमिपाः देवदेवस्य चक्रं तस्य चक्रं या विभा तया छादित सर्वाङ्गं मां हिंसतु शत्रवः देवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वाङ्गं मां हिंसतु ग्रामीणाः देवदेवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वाङ्गं मां हिंसतु दुर्जनाः देवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वाङ्गं मां हिंसतु व्याधयाः देवदेवस्य चक्रं तस्य चक्रस्या विभा तया छादित सर्वाङ्गं मां हिंसतु सर्वतः श्रीगौतमस्य या मुद्रा तस्यायाः विलब्धया ताभिरप्यधिकं ज्योतिरर्ह सर्वनिधीश्वरा पातालवासिनो देवा देवा भूपीठवासिनः स्वः स्वः स्वर्गवासिनो देवा सर्वे रक्षन्तु मामिताः लब्धियो एतो परमाब्धिलब्धया ते सर्वे मुनियो देव्या
मां संरक्षन्तु सर्वदा। ॐ श्रीं ह्रीं शीघ्रतिलक्ष्मी गौरी चण्डी सरस्वती जयाम्बा विजया क्लीन्ना अजिता नित्या मदद्रवा। कामांगा कामबाणा चा सानंदानंदमालिनी माया मायाविनी रौद्री कला काली कले प्रिया। एताः सर्वमहादेव्यो वर्तन्ते अजगत्रये मम सर्वाः प्रियच्छन्तो कान्तिं लक्ष्मीग्रतिं मतिम्। दूर्जिना भूतवेतालाः पिशाचा मुद्गलस्तथा ते सर्वे उपशाम्यन्तो देवदेव प्रभावता। देव्यो गोप्युषु दुष्प्रापाः श्रीऋषिमण्डल एस्तवाः भासिस्तस्तीर्थनाथेन जगत्प्राणकृतो नगा। ऋणे राजकुले वह्नौ जले दुर्गे गजे हरौ शमशाने विपिने घोरे स्मृतो रक्षति मानवं। राज्यभ्रष्टा निजं राज्यं पदभ्रष्टा निजं पदं लक्ष्मीभ्रष्टां निजां लक्ष्मीं प्राप्नुवन्ति न संशयाः। भार्यार्थी लभते भार्या पुत्रार्थी लभते शुकं धनार्थी लभते वित्तं नराः स्मरणमात्रिताः। स्वर्णे रौप्ये अथवा कांसे लिखित्वा यस्तु पूजयेत् तस्य वेष्टि महासेथिर्गृहे वसति शाश्वतीम्। पत्र लिखे त्वेवं कल के मूर्धिन वा भुजे धारिताः सर्वदा दिव्यं सर्वभीति विनाशिनं। भूतैः प्रेतिर्गृहे यक्षे पिशाचैर्मुद्गले स्थिता वात पित्त कपोटपुत्र मोच्यते नात्र संशयाः। त्रिपीठवर्तना शाश्वता जिनाः ते स्तुतेर्वन्दतेर्दृष्टेर् यत् फलं तत्फलं स्मरते। एतद् गोप्यं महास्त्रोतं नादेयं यस्य कस्यचित् मिथ्यात्ववासेनो दे बालहत्या पदे पदे। आचाम्लादितपः कृत्वा पूजयत्वा जिनावलिम् अष्टसहस्रिको जाप्या कार्यस्तत्तिशतहेतवे शतमष्टोत्तरं प्रातेर् ये पठन्ति दिने दिने तेषां नाव्याधियो देहे प्रभवन्ति न संशयाः। अष्टमासावधिं यावत् प्रातः प्रातस्त्वया पठेत् स्तोत्रमेतन् महातेजस् अरहद् बिम्बं स पश्यति। दृष्टे सतरते बिम्बे भवे सप्तमके ध्रुवं
पदं प्राप्नोति विसृतं परमानन्दसम्पदा। ॐ ह्रां ह्रीं ह्रों ह्रों ह्रैं ह्रैं ह्रौं ह्रः अस्या उषा सम्यक् दर्शन ज्ञान चारित्रेभ्यो ह्रीं नमः इति ऋषिमण्डल स्तोत्रं सम्पूर्णम्।